स्टार्ट पढ़ने में क्या क्या ने स्टार्ट आह यस ओके गणेश शारदा गुरु ब्योन महा पद्मार्कम गजाननम हरनिशम अनेकदंत दंत भक्तानाम एक उपासमहे श्री महागणपतये नमः गुरु वे सर्व विषजे भवरोगिनाम निजये सर्व विद्यानाम श्री दक्षिणा मूर्तये नमः श्रीसद्गुरुचरणारविन्दाभ्यां नमः या देवी स्तूयते नित्यं विबुद्धे वेदपारगैः सा मे वसतु दिवाग्रे ब्रह्मरूप स्वरस्वती श्रीमहासरस्वत्यै नमः श्रीमहादेव्यै नमः पीताम्बरकरविराजित मोदकी सरसिदं करुणासमुद्रम् राधासहायम् अतिसुन्दरमन्दहासं वाताल एषमनिशं हृदि भावयामि नारायण अखिलगुरु भगवन् नमस्ते दशक ऐटि ऐट् सन्तानगोपालः प्राग्रेवाचार्यपुत्रा हृतिनिशमनया स्वीय सुट्सूनुवीक्षां काङ्ख्यन्त्या भलिम प्राप्य तेनाचित धातुशापाधिण्यान्वित कशुप भवान् शौरी जान कम स भगना आनीयना प्रदर्श स्वदमनयता पूर्वपुत्रे श्लोक टू कल्यताम रागम श्रुतदेव इति बहुलाश्वं नपतिं च भक्तिपूर्णं युगपत्वमनुग्रहीतु कामो मिथिलां प्रापित तापसै समेतः मोक्षाब्दिराग गच्छन् द्विमूर्तिर्वयोर्युगपन्निकेतं हेकेन भूरि भूरिविभवैः विहितोपचारः अन्येन तद्दिनभ्रतेश्च फलौ दनादैः तुल्यम प्रसेदित ददाथ च मुक्तिमाभ्याम श्लोक 4 सांद्रानंदा रागम भूयोथ धारवत्या द्विजतनय मृति तत्पला पान पित्वं पोवा देवं निरुंद्या दिति किल खतयन विश्व उडाप्य सोडाह जिष्णोर गर्वं विनेतुं स्वयं मनुजधिया कुंटिता चास तत्वारूढा विधा परमतमपद प्रेक्षणे नेति अष्टा नष्टा हष्टास्य पुत्रा पुनरपि प्रेक्षया कष्टवादः स्पष्टो जातो जनानाम् अद तदवसरे द्वारकामापपार्थः मैत्र्या तत्रोषितोऽसौ नववसुतः विमृतौ विप्रवर्यप्रदम् श्रुत्वा चक्रे प्रतिज्ञाम् अनुप्रभृतसुतः सन्निवेक्षे कृशानु मानीसत्त्वां मानीसत्त्वाम पृष्ट्वा द्विजनिलय गतो बाणजालैर्महाश्रैः रुन्धानसूति गेहम् पुनरपि सहसा कुमारे याम्या मैंद्री सुरवर नगरी विद्या साध्य सद्य मेघोद्योग प्रतिशन उत भूत साधम तेन प्रतीची दिशमति जविना चंदन नाभियात लोकालोकं व्यतीतः तिमिरभरमतो चक्रधाम्ना निरुन्धन् चक्रां सितमतविजयं पश्य पश्येति वारां पारे त्वं प्राददर्शः किमपि हितमसां दूरदूरं पदन्ते तत्रासीनं भुजङ्गादिपशयनतले दिव्यभूषायुधा देहि आबितं पीतचेलम प्रतिदिनव जलदशामलम श्रीमदंगम मूर्तिरनामीशितारम परमिहति श्रुणाम एकमर्तम सुतीनां धामेवत्वं परात्मन प्रिय सकसहितो नेमित क्षेम रूपम युवामामेव विव्र विवर्तन् विपिन्नो विभिन्नौ सन्दृष्टं स्वयमहमहार्षं द्विजसुतान् न एतं इतिखलो इति खलु वितीर्णान् परममोन् द्विजाया दायादाः प्रणुतमहिमा पाण्डुजनुषा एवं नानाविहारैः जगदभिरमयन् वृष्णि वंशं प्रपुष्णन्न निजानो यज्ञ भेदैहि अतुल विरतिभिः प्रियणेनि प्रीणयन्नीण नेत्राह भू भारक्षे पदं भाः पदकमलजुशाम् मोक्षणायावतीर्णः पूर्णं ब्रह्मैव साक्षात् यदुद्य रूषितत्वं व्यलासीः प्रायेण धारद्वारवत्यामृतदैव तदा नारदत्वत्र सार्दः तस्माल्लेभे कदाचित् खलु सुकृतनिधिः त्वत्पिता तत्त्वबोधं भक्तानामग्रयाहि स च खलु मतिमान् उद्धवस्त्वत्त एव प्राप्तो विज्ञानसारम्

सर्वतः सर्वलोकाः सत्वं विश्वार्थिशान्तिः पवनपुरपते भक्तिपूर्त्यै च भूयाः सर्वत्र गोविन्दनामीर्तनं गोविन्द गोविन्द हरि ओं सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द श्रीगुरवैरपचरणं

श्रुदतेव यदि श्रुतं विजेन्द्रं बगुलास्वं निरुपतिं च भक्तिपूर्णम् युगपत्त्वम् अनुग्रहीतु कामो मिथिलां प्रापि तदा बसैस्मैतः கச்சி மூத்திருபயோரியுபந்தேதே கேதூரிவிபவர்விச்சார அநே தினைச்சலௌதானை துளியம் பிரசேதித்தோ ூயோர தனய திராபி கோவம் நருத்திய நருத்தையில கதையன் விஸ்வோடாப்போடாஹிம் வினே தயி மனுஜதி ஆண்டிதான் रूढां विदातुं परमतपपत प्रेक्षे नेति वन्ये नष्टा अष्टास्य भुद्राग पुनरपि तव दुभेख्या कष्टवादः स्पष्टो जादो जानान् जानानाम् अददसवदवसरे वरगामारभार्तग मैं त्यादत्रोसि दोसौ नवमसुतमृतौ प्रदो प्ररोदं श्रुत्वा चक्रे प्रतिज्ञा अनुबगृद सन्निवेक्ष्ये कृ क्र, कृशानुं क्र, मानिस्पत्वाम मा दृष्ट्वा विज निलय गतो पानजालैर्महास्त्रैः ृन्दानसूदिकेऽहं पुनरपि सगसा दृष्टनस्ते कुमारे यां याम्रैन्द्रीं तदा सोरवरनगरिः विद्यया साध्य सद्यो मोघात्योः भदिष्यन् हुद हुदभुजि भवता सस्मितं सार्धं तेन प्रदीचिं सम् नाभियातो लोकालोकं तिमिरपरमदो चक्रदाम्ना निरुन्दन् चक्रां सुक्लिष्टदृष्टिं स्थितमत विजयं पश्य पश्येति वारा पारे त्वं पस्ये प्राददशः किमपि हि दमसां दूरदूरं पदन्ते

त्वं परा परात्मन् प्रियसह प्रियसः सहितो निमित क्षेमरूपम् इवामेव त्वावधिह वृ व्रु, वृ व्रु, वृन् विवृदान् दर्हितबातया विभिन्नो सन्द्रष्टुं स्वयमहमहाषम् इति च सुधान् न एतंत्रागेदानिधि खलु विधीनान् पुनरमुन् विजायातायातः प्रणदमहिमा पाण्डुजनुषा एवं नानाविकारैः ना जगद् जगदभिरमयन् वृष्णिवंशं प्रभुष्णन् निजानु यङ्ग्यभेदैः अदुलभिगृदिभिः प्रणी ीणयन्नेन प्री, भूभाराक्षे पदम्बा पदकमलजुषा मोक्षणायवतीर्णः पूर्णं भृग्मैवात् यदु यदुषु मनुजता रुषि दुस्तं व्यलाशीः प्राया प्रायाणे ृत अयि तथा नारदस्तत्र सार्दत्रः तस्मां तस्मां लेपे कदाचित् कचित्कलु सुगृदनिधि निधिः त्वद्विद तत्त्वबोधम् भक्तानामग्रयायी च स च खलु मदिमम् उत्तमस्तत्व प्राप्तो विज्ञानसारं सखिल जन जनहि दा या तु नास्ते बोयं कृष्णावतारो जयति तव विपो यत्र सौगार्तभीति स्नेहत्वे सानुराग अदुलैर अदुलैरस्रमैर्योगभेदैः आर्तिं दीत्वा स्म संस्थाम् अमृतपदमहुः സത്വം വിശ്വാതിന്യ പുരപത്തെ ഭക്തിപൂർത്തൈ ചൂയാത്ര ഗോവിന്ദനമസങ്കീർത്ത ഗോവിന്ദ ഗോവിന്ദ ശ്രീഗുരുവൈർപ്പ ചരണം